चिताचिन्तर्यो मध्ये बिन्दुमात्रं विशेषता सजीवं दहते चिंता निर्जीवं दहते चिता। अत्र सुभाषितं चिता पदच्छेदं कुर्मः। चिताचिन्तर्यो मध्ये, अत्र चिताचिन्तयोः मध्ये, अत्र विसर्गस्य रेफादेशः अस्ति। चिताचिन्तयोः, चिता च चिन्तयात् चिन्ता च, अत्र द्वन्द्वसमासः, उभय पद पदार्थ द्वन्द्वसमासः अस्ति। सम्पूर्णः पदच्छेदः चिताचिन्तयोः मध्ये बिन्दुमात्रं विशेषता सजीवं दहते चिंता निर्जीवं दहते चिता। अत्र चिता एवं चिंता उभयोः शरीराय हानिकारक अस्ति। चिता दहते निर्जीव शरीरम, परंतु सजीव शरीरम अर्थात जीवंतं मनुष्यमेव ज्वालयितुं चिंता समर्थः अस्ति। अत्र चिंता न करणीयम्। धन्यवादः।